उत्तरायणे चैत्रमासे श्रीरामनवम्यां शुभतिथौ भृगुवासरे शुभवासरे पुनर्वसु नक्षत्रे शुभयोग शुभकरण एवं गुणविशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य आदिमध्यान्तर्हितस्य अगणितानेक दिव्यावतारस्य देवोत्तमस्य जगत्कुटुम्बिनः जगद्रक्षणार्थं लीलया अवतीर्णस्य भद्राचल सीता लक्ष्मण समेत श्रीरामचन्द्रस्वामिनः कैङ्कर्यरूपं श्रीमद्वेदमार्ग प्रतिष्ठापनाचार्याणाम् उभयवेदान्ताचार्यपीठाधिपतीनां जगदाचार्याणां श्री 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 त्रिदण्डि श्रीमन्नारायण रामानुजजीयर् स्वामी श्रीचरणानां मंगलाशासन पुरस्सरं लोककल्याणार्थं राजराष्ट्राभिवृद्ध्यर्थं क्षेत्राभिवृद्ध्यर्थं सकल संपत्समृद्ध्यर्थं समस्त मंगलावाप्त्यर्थं श्री सीता लक्ष्मण समेत श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य देवदेवोत्तमस्य भद्राचल सीता लक्ष्मण समेत श्रीरामचन्द्रस्वामिनः संवत्सर प्रयुक्त वसंतपक्ष नवाह्निकध्वजारोहण तिरुकल्याण महोत्सवाख्ये कर्मणि आह्निक तृतीय दिवसे श्रीरामचन्द्र श्रीरामनवमी दिव्य कल्याण महोत्सवं करिष्ये। अंता ఒకసారి చెప్పండి शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वा विघ्नोपा शान्तये यस्यद्विरदा वक्त्राद्याः पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये भगवदाज्ञया भगवत्कैंकर्यरूपं మీ అందరూ కూడా మీ గోత్రం చెప్పుకోండి అంతా కూడా గోత్రస్య నామధేయస్య సకుటుంబస్య సపరివారస్య క్షేమ